पुरा कस्मिंश्चित् ग्रामे एका निर्धना वृद्धा स्त्री न्यवसत्। तस्याः च एका दुहिता विनम्रा मनोहरा च आसीत्। एकदा माता स्थाल्यां तण्डुलान् निक्षिप्य पुत्रीमादिशत्। सूर्यातपे तण्डुलान् घगेभ्यो रक्ष। किञ्चित् कालादनन्तरम् एको विचित्रः काकः समुड्डीय तस्याः समीपम् आगच्छत्। न एतादृशः स्वर्णपक्षो रजतचञ्चुः स्वर्णकाकस्तया पूर्वं दृष्टः। तं तण्डुलान् खादन्तं हसन्तं च विलोक्य बालिका रोदितुमारब्धा। तं निवारयन्ती सा प्रार्थयत्, तण्डुलान् मा भक्षय, मदीया माता अतीव निर्धना वर्तते। स्वर्णपक्षः काकः प्रोवाच, मा शुच, सूर्योदयात् प्राक् ग्रामात् बहिः पिप्पलवृक्षमनु त्वया आगन्तव्यम्। अहं तुभ्यं तण्डुलमूल्यं दास्यामि। प्रहर्षिता बालिका निद्रामपि न लेभे। सूर्योदयात् पूर्वमेव सा तत्र उपस्थिता। वृक्षस्य उपरि विलोक्य सा च आश्चर्यचकिता सञ्जाता यत् तत्र स्वर्णमयः प्रासादो वर्तते। यदा काकः शयित्वा प्रबुद्धस्तदा तेन स्वर्णगवाक्षात् कथितम्, हंहो बाले, त्वमागता? तिष्ठ, अहं त्वत्कृते सोपानम् अवतारयामि। तत् कथय, स्वर्णमयं, रजतमयं, ताम्रमयं वा? कन्या अवदत्, अहं निर्धनमातुः दुहिता अस्मि। ताम्रसोपानेनैव आगमिष्यामि। परं स्वर्णसोपानेन सा स्वर्णभवनम् आरोहत। चिरकालं भवने चित्रविचित्रवस्तूनि सज्जितानि दृष्ट्वा सा विस्मयं गता। श्रान्तां तां विलोक्य काकः अवदत्, पूर्वं लघुप्रातराशः क्रियतां। वद, त्वं स्वर्णस्थाल्यां भोजनं करिष्यसि किं वा रजतस्थाल्याम् उत ताम्रस्थाल्यां? बालिका वदत्, ताम्रस्थाल्यामेव अहं निर्धना भोजनं करिष्यामि। तदा सा आश्चर्यसहिता सञ्जाता यदा स्वर्णकाकेन स्वर्णस्थाल्यां भोजनं पर्यवेशितं। न एतादृशं स्वादुभोजनम् अद्य अवधि बालिका खादितवती। काको अवदत्, बालिके, अहमिच्छामि यत् त्वं सर्वदा अत्र एव तिष्ठ। परं तव माता तु एकाकिनी वर्तते, अतः त्वं शीघ्रमेव स्वगृहं गच्छ। इत्युक्त्वा काकः कक्षाभ्यन्तरात् तिस्रः मञ्जूषाः निस्सार्य तां प्रत्यवदत्, बालिके, यथेच्छं गृहाण मञ्जूषामेकां। लघुतमा मञ्जूषां प्रगृह्य बालिकया कथितम्, इयतेव मदीयतण्डुलानां मूल्यं। गृहमागत्य तया मञ्जूषा समुद्घाटिता। तस्यां महार्हाणि हीरकाणि विलोक्य सा प्रहर्षिता तद्दिनात् धनिका च सञ्जाता। तस्मिन्नेव ग्रामे एका अपरा लुब्धा वृद्धा न्यवसत्। तस्याः अपि एका पुत्री आसीत्। ईर्ष्यया सा तस्य स्वर्णकाकस्य रहस्यं ज्ञातवती। सूर्यातपे तण्डुलान् निक्षिप्य तया अपि स्वसुधा रक्षार्थं नियुक्ता। तथैव स्वर्णपक्षः काकः तण्डुलान् भक्षयन् तामपि तत्रैव अकारयत्। प्रातस्तत्र गत्वा सा काकं निर्भर्त्सयन्ती प्रावोचत्, भो नीचकाक, अहमागता, मह्यं तण्डुलमूल्यं प्रयच्छ। काको अब्रवीत्, अहं त्वत्कृते सोपानम् अवतारयामि। तत् कथय, स्वर्णमयं, रजतमयं, ताम्रमयं वा? गर्वितया बालिकया प्रोक्तं, स्वर्णमयेन सोपानेन अहम् आगच्छामि। परं स्वर्णकाकस्तत्कृते ताम्रमयं सोपानमेव प्रायच्छत्। स्वर्णकाकस्तां भोजनमपि ताम्रमये स्थाल्यामेव अकारयत्। प्रतिनिवृत्तिकाले स्वर्णकाकेन कक्षाभ्यन्तरात् तिस्रः मञ्जूषाः तत्पुरः समुक्षिप्ताः। लोभाविष्टा सा बृहत्तमा प्रमञ्जूषां गृहीतवती। गृहमागत्य सा तर्षिता यावत् मञ्जूषाम् उद्घाटयति तावत् तस्यां भीषणः कृष्णसर्पो विलोकितः। लुब्धया बालिकया लोभस्य फलं प्राप्तं।
तदनन्तरं सा लोभं परित्यजत्।